अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। अद्यतनं दिनं भारतीयलोकतन्त्रस्य इतिहासे अस्ति अत्यन्तं महत्त्वपूर्णम्। प्रधानमन्त्री नरेन्द्र मोदी सर्वतः दीर्घकालं यावत् देशस्य नेतृत्वकर्ता प्रधानमन्त्री संवृत्तः। पण्डित जवाहरलाल नेहरूवर्यम् अपि पृष्ठीकृतवान् असौ। राष्ट्रीय जनतांत्रिक संयुति प्रशासनस्य 12 वर्षपूर्तिमालक्ष्य विशिष्टोपवेशनमद्य एनडीए इति प्रशासनयुतानां सर्वराज्यानां केन्द्रशासितप्रदेशानां च मुख्यमन्त्रिणः उपमुख्यमन्त्रिणः संयुतिसम्बद्धाः संघटकदलानां नेतारः अपि भवेयुः सम्मिलिताः। वैश्विक नेतारः प्रधानमन्त्रिणं नरेन्द्र मोदिनं शुभकामनाः ख्यापितवन्तः। प्रधानमन्त्रिणः नरेन्द्र मोदिनः परिवर्तनकारी नेतृत्वस्य ग्लोबल साउथ इत्यस्य स्वरस्य च दृढीकरणसङ्कल्पः प्रशस्तः। राज्यसभा निर्वाचनात् पूर्वं राजनीतिकः संघर्षः तीव्रीभूतः। मध्यप्रदेशतः राज्यसभा प्रत्याशिन्याः मीनाक्षी नटराजन् इत्येतस्याः नामाङ्कनं निरस्तं। सूचना गोपनपरः अस्ति आरोपः। होर्मुज़ इत्यत्र ईरान द्वारा संयुक्तराज्यामेरिकादेशस्य उदग्रयानस्य ध्वस्तीकरणात् परं संयुक्तराज्यामेरिकादेशस्य प्रत्युत्तरक्रमः। ईरान देशस्य वायवीय सुरक्षादितन्त्रम् आक्रान्तम्। सम्प्रति च वार्ताः विस्तृतीकृताः। अद्यतनं दिनं भारतीयलोकतन्त्रस्य इतिहासे अत्यन्तं महत्त्वपूर्णं दिनमस्ति। प्रधानमन्त्री नरेन्द्र मोदी सर्वतः दीर्घकालं यावत् देशस्य नेतृत्वकर्ता प्रधानमन्त्री संवृत्तः। प्रधानमन्त्रिणा नरेन्द्र मोदिना देशस्य प्रथमप्रधानमन्त्रिणः पण्डित जवाहरलाल नेहरू इत्येतस्य वर्षदशकानां पुरातनं कीर्तिमानं ध्वस्तीकृतम् इति। राष्ट्रीय जनतांत्रिक संयुति प्रशासनस्य 12 वर्षपूर्तिमालक्ष्य विशिष्टोपवेशनम् अद्य भवेत्। एनडीए इति प्रशासनयुतानां सर्वराज्यानां केन्द्रशासितप्रदेशानां च मुख्यमन्त्रिणः उपमुख्यमन्त्रिणः संयुतिसम्बद्धाः संघटकदलानां नेतारः अपि एतस्मिन् सम्मेलने उपस्थिताः भवेयुः इति। वैश्विक नेतारः प्रधानमन्त्रिणं नरेन्द्र मोदिनमालक्ष्य स्वशुभकामनाः ख्यापितवन्तः। तावत् अनेकदेशस्य नेतृभिः प्रधानमन्त्रिणः नेतृत्ववैशिष्ट्यमुद्दिश्य प्रशंसापराणि वचनानि पुरस्कृतानि। ध्यातव्यमस्ति यद् वैश्विकपरिदृश्ये प्रधानमन्त्रिणः मोदिनः उपस्थितिः सर्वैः भृशं प्रशंस्यते एव। तदीय परिवर्तनकारी नेतृत्वस्य ग्लोबल साउथ इत्यस्य स्वरस्य च दृढीकरणसङ्कल्पः अपि तावत् वैश्विकनेतृभिः एतस्मिन् क्रमे प्रशस्तः इति विशेषः। प्रधानमन्त्री नरेन्द्र मोदी ह्यः कुवैत देशस्य अमीर शेख मिशाल अल अहमद अल जाबेर अल सबाह इत्यनेन सह दूरभाषेण संवादं साधितवान्। उभाभ्यां नेतृभ्यां पश्चिमैशिया क्षेत्रे वेगेन परिवर्तमानसुरक्षास्थितीनां विषये चर्चा कृता। प्रधानमन्त्री मोदी तत्क्षेत्रे वर्धमानस्य संघर्षस्य विषये गभीरां चिन्तां व्यक्तवान्। कुवैत देशस्य सम्प्रभुतायाः क्षेत्रीयाखण्डतायाः च विरुद्धं निरन्तरं जायमानानाम् आक्रमणानां कठोरभर्त्सनां तावत् भारतपक्षतः असौ पुनरपि विहितवान्। सहैव संवादक्रमे तेन उक्तं यत् वर्तमानसङ्कटस्य समाधानं संवादेन कूटनीत्या संघर्षशमनप्रयत्नैः एव सम्भवति इति। प्रधानमन्त्रिणा तावत् शीघ्रमेव तत्क्षेत्रे शान्तिस्थापनं विधातुमपि प्रयासविषये पुनरुक्तम्। कुवैत देशे निवसतां भारतीयसमुदायस्य जनानां सुरक्षाकल्याणादिकं प्रति सन्नद्धस्य अमीर शेख मिशाल अल अहमद अल जाबेर अल सबाह इत्येतस्य वैयक्तिकावधानप्रदानाय प्रधानमन्त्री मोदी तम् आलक्ष्य विशिष्य कृतज्ञताम् अपि प्रकटितवान्। केन्द्रीय गृहमन्त्री अमित शाहः लैंड पोर्ट मैनेजमेंट सिस्टम इत्यस्य शुभारम्भं विहितवान्। एतदवसरे गृहमन्त्री निरूपितवान् यत् अस्मदीयप्रशासनेन सुरक्षाक्षेत्रमुद्दिश्य विशेषतः अवधानं दीयमानमस्ति।
तेन उक्तं यद् वयं सर्वतः उत्कृष्टं प्रविधिसमन्वितं च सीमाक्षेत्रं विधातुं संकल्पिताः स्मः इति। लैंड पोर्ट का इस तेजी से विकास होने के बाद न केवल व्यापार बढ़ा है, न केवल सुरक्षा सुनिश्चित हुई है, न केवल अवैध व्यापार को वैध व्यापार में बदलने का काम हुआ है, परंतु सीमावर्ती क्षेत्र के संपूर्ण विकास की परिकल्पना में सीमांत गांवों और सीमांत जिलों के अंदर जो पलायन की सबसे बड़ी समस्या थी, इसमें भी लैंड पोर्ट ने एक प्रकार से बहुत महत्वपूर्ण योगदान दिया है। एतस्मिन्नेव अवसरे गृहमन्त्री सहर्षं ह्यः प्रतिपादितवान् यत् देशस्य इतिहासे दिवसः एषः सर्वदैव संस्मरणीयः सिद्धः स्यात्, यतः प्रधानमन्त्रिणा स्वकार्यकालस्य 12 वर्षाणि पूरितानि। वस्तुतः मोदीवर्येण सर्वथा देशसेवा एव संकल्पत्वेन स्वीकृता अस्ति इति। मोदी जी प्रधानमंत्री के रूप में लगातार चुने हुए प्रधानमंत्री के रूप में 4398 दिन का कार्यकाल आज पूरा करेंगे और कल श्री जवाहरलाल नेहरू जी के रिकॉर्ड को तोड़कर इसको पार कर जाएंगे। तो देश में चुने हुए प्रधानमंत्री के रूप में लगातार देश की सेवा करने का सौभाग्य हमारे वर्तमान प्रधानमंत्री श्री नरेंद्र मोदी जी को मिलेगा। और इस समय में, एक कालखंड में जन कल्याण को सबसे पहले अपने शासन का सूत्र बनाया। प्रधानमन्त्रिणः नरेन्द्रमोदिनः 12 वर्षपरः कार्यकालः नूनं राष्ट्रार्थं बहुविभिः ऐतिहासिकोपलब्धिभिः परिपूर्णः सिद्धप्रायः। एतस्मिन् सन्दर्भे केन्द्रीयमन्त्री अर्जुन राम मेघवाल इत्यसौ उक्तवान् यत् मोदी प्रशासनकाले न्यायपालिका कार्यपालिका च अधिकं सुदृढे अभवताम् इति। तदनुसारेण प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे देशेन तादृशीः सफलताः प्राप्ताः याः पूर्वं कल्पनातीताः एव आसन्। राज्यसभा निर्वाचनात् पूर्वं राजनीतिकः संघर्षः दृश्यमानः अस्ति। मध्यप्रदेशतः राज्यसभा प्रत्याशिन्याः मीनाक्षी नटराजन् इत्येतस्याः नामाङ्कनं निरस्तं जातम्। आरोपः अस्ति यत् तया सूचनानां गोपनं कृतम् इति। कश्मीरोपत्यकायाः लद्दाख प्रदेशेन सह सम्पर्कः अधुना आवर्षम् अविच्छिन्नः स्यात्। वस्तुतः ह्यः जोजिला सुरङ्गायाः निर्माणक्रमे महत्त्वपूर्णोपलब्धिः दृष्टिङ्गता। सुरङ्गायाः आरम्भान्तबिन्दु परस्परं संयुत्याम् अभवताम्। केन्द्रीय मार्ग परिवहन मंत्री नितिन गडकरी इत्यसौ जोजिला सुरंगां निरीक्षितवान्। एतस्मिन् अवसरे जम्मू कश्मीर प्रदेशस्य मुख्यमंत्री उमर अब्दुल्ला इत्यसौ उपराज्यपालः मनोज सिन्हा इत्यसौ च तेन सह उपस्थितौ आस्ताम्। ध्यातव्यमस्ति यत् एषा सुरंगा 11,500 मीटर मितात् अपि उच्चस्थित्याम् अस्ति। अथ एतस्याः सुरंगायाः दीर्घता 13 किलोमीटर मितात् अपि अधिका अस्ति। एतस्याः सुरंगायाः शिलान्यासः 18,200 मे मासे प्रधानमन्त्रिणा मोदिना विहितः आसीत्। तावत् केन्द्रीयमन्त्री नितिन गडकरी इत्यसौ एतां सुरंगाम् अत्यन्तं महत्त्वपूर्णां प्रख्याप्य भविष्यस्य सुरंगा एषा इत्येवं प्रख्यापितवान्। नवीकरणीयोर्जाक्षेत्रं संवर्धयितुं रक्षामन्त्रालयेन विशिष्टः पदक्षेपः विहितः। रक्षामन्त्रालयस्य रिक्तानां भूखण्डानाम् अधिकाधिकः उपयोगः स्यात्, तदर्थं मन्त्रालयेन सङ्कल्पितमस्ति। रक्षामन्त्री राजनाथसिंहः उत्तरप्रदेशस्य सीतापुर इत्यत्र 850 प्रहेलमिते रिक्तक्षेत्रे सौरोर्जापरियोजनायाः कृते अनुमतिं प्रदत्तवान्। रक्षामन्त्रालयेन समारब्धासु योजनासु एषा विरला विशिष्टा प्रथमा च एतत् क्षेत्रीया परियोजना अस्ति। एषः पदक्षेपः स्वच्छोर्जायां सततविकासे पारम्परिकोर्जास्रोतस्सु निर्भरताम् अपाकरणदिशि क्रियमाणान् शासकीयप्रयासान् तत्प्रतिबद्धतां च संसूचयति।
एतां परियोजनां रक्षामन्त्रालयस्य एकीकृतमुख्यालयः रक्षासम्पत् महानिदेशालयः च युगपत् प्रवर्तयिष्यतः। रक्षामन्त्रालय, एनटीपीसी, डीजीईडी इत्येते परियोजनायाः कार्यान्वयनं सुनिश्चेतुं समन्वयं विधास्यन्ति इति। केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधानः जून मासस्य 21 दिनाङ्के आयोक्ष्यमाणां नीट इत्याख्यां प्रतियोगि परीक्षाम् आलक्ष्य एनटीए कार्यालयं गत्वा परीक्षासज्जताः समीक्षितवान्। धर्मेन्द्र प्रधानः उक्तवान् यत् परीक्षां स्पष्टरीत्या सम्पन्नां कारयितुं सम्बद्धाधिकारिभिः सह वार्तां कृतवान्। एतन्मध्ये केन्द्रीयमन्त्रिमण्डलस्य सचिवस्य नेतृत्वे सम्बद्धविभागानां सचिवैः सह उच्चस्तरीयम् उपवेशनमपि जातम्। परीक्षाक्रमे सहयोगार्थं सर्वराज्यानां मुख्यमन्त्रिणः प्रति अनुरोधपत्रमपि लिखितं गतम्। आगामिषु दिनेषु भारतप्रशासनस्य गृहसचिवः अपि एतद्विषये उच्चस्तरीयम् उपवेशनं कुर्यात्। सहैव धर्मेन्द्रप्रधानः छात्रान् तत्परिपालकान् च प्रति आश्वासनं ख्यापितवान् यत् एतस्मिन् पर्याये परीक्षा सर्वथा निर्दुष्टा त्रुटिरहिता च भविष्यति इति। पश्चिमबङ्गालराज्ये तृणमूल कांग्रेस दले प्रवर्तमाने झञ्झावातक्रमे भाजपा नेता शहजाद पूनावाला इत्यसौ एतद्दलीय नेतृत्वम् आलक्ष्य वचनविशेषं ख्यापितवान्। असौ साग्रहं विज्ञापितवान् यत् तृणमूल कांग्रेस दलस्य 60 विधायकाः आत्मानं विशुद्धदलत्वेन प्रतिपाद्य ममता बनर्जी, अभिषेक बनर्जी इत्येताभ्यां दौर्यं साधयन्तः सन्ति। असौ आरोपितवान् यत् ममता बनर्जी इत्येतस्याः भ्रातृव्यमोहकारणेन दलं तस्याः नियन्त्रणात् बहिः गम्यमानमस्ति इति। होर्मुज़ इत्यत्र ईरान द्वारा संयुक्तराज्यामेरिकादेशस्य उदग्रयानस्य ध्वस्तीकरणात् परं संयुक्तराज्यामेरिकादेशस्य प्रत्युत्तरक्रमः समक्षमायातः ईरान देशस्य वायवीयसुरक्षादितन्त्रम् आक्रान्तम् इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।